ॐ श्री सूर्यदेवाय नमः श्री मार्ताण्डस्तोत्रम् गाढान्धकारहरणाय जगद्दिताय ज्योतिर्मयाय परमेश्वरलोचनाय मन्देह दैत्यभुजगर्वविभञ्जनाय सूर्याय तीव्रकिरणाय नमो नमस्ते छायाप्रियाय मणिकुण्डलमण्डिताय सुरोत्तमाय सरसीरुह बान्धवाय मकुटाय विकर्तनाय सूर्याय तीव्रकिरणाय नमो नमस्ते संज्ञावधूहृदय पङ्कज पदाय गौरीशपङ्कजभवाच्युतविग्रहाय लोके क्षणाय तपनाय दिवाकराय सूर्याय तीव्रकिरणाय नमो नमस्ते स श्वभद्रशकटाय ग्रहाधिपाय रक्ताम्बराय शरणागतवस्तलाय जाम्बूनदाम्बुजकराय दिनेश्वराय सूर्याय तीव्रकिरणाय नमो नमस्ते आम्नाय भारभरणाय जलप्रधाय तोयापहाय करुणामृतसागराय नारायणाय विविधामरवन्दिताय सूर्याय तीव्रकिरणाय नमो नमस्ते सूर्याय तीव्रकिरणाय नमो नमस्ते इति श्रीमार्ताङ्गस्तोत्रं सम्पूर्णम्